नमस्कारः। नमासभाभ्य सभापतिभिश्च विश्वविद्यालय अनुदान आयोगेन प्रदत्त ई पाठशालाया ज्योतिषगणितस्य ई स्नातकोत्तर पाठ्यक्रमे अद्य भवतां भवतीनां जिज्ञासूनां मित्राणां च अहं स्वागतं करोमि। अद्य ज्योतिर्गणित विषयस्य नवम पत्रम पंच सिद्धांतिका इति पत्रे त्रयोदश पाठः पठामः, यस्य नाम सूर्य सिद्धांते रविग्रहणम्। अर्थात सूर्य सिद्धांतानुसारेण सूर्यग्रहणम्। पाठस्य पठनात् पूर्वं कानिचन उद्देश्यानि सन्ति, तान् पश्यामः। सूर्यग्रहण विषये छात्राणां ज्ञानं स्यात्। विशेषतया सूर्यसिद्धान्तानुसारेण सूर्यग्रहणज्ञाने छात्राः दक्षाः भविष्यन्ति। सूर्यग्रहणे लम्बननत्योः किं वैशिष्ट्यमिति इत्यपि छात्राः ज्ञास्यन्ति। वराहमिहिरोक्त सूर्यसिद्धान्तापेक्षया प्रचलितसूर्यसिद्धान्तस्य किम् अन्तरं साम्यं वा इति ज्ञानं छात्राः प्राप्स्यन्ति। पाठोऽयं ज्योतिर्गणितं सम्बद्धः, अतः विविधेषु शास्त्रेषु ग्रहगणितीयविषयेषु ग्रहणं महत्त्वपूर्णं वर्तते। तच्च ग्रहणं सर्वेषां ग्रहाणां भवति, तथापि द्वौ एव तस्य महत्त्वपूर्णं भेदौ वर्तेते। ग्रहणं नाम छाद्यछादकयोः अन्तराभावत्वम्। तत्र सूर्यचन्द्रयोः ग्रहणचर्चा सर्वत्र सर्वेषु सिद्धान्तग्रन्थेषु प्राप्यते। प्राचीनकाले अपि ये ये पञ्चसिद्धान्ताः आसन् तेष्वपि ग्रहणस्य चर्चा विस्तृततया विहिता अस्ति। तेषु पञ्चसु सिद्धान्तेषु सूर्यसिद्धान्तः महत्त्वपूर्णः, प्रामाणिकः, स्पष्टतमश्च विद्यते। यथोक्तं वराहमिहिरेण स्पष्टतरः सावित्रः इति। ज्योतिषशास्त्रस्य अष्टादश प्रवर्तकेषु प्रथम सूर्य एव। भगवतः सूर्याद् सूर्यदेवस्य शास्त्रस्य प्रवृत्तिः जाता। अर्थात भगवतः सूर्यस्य देवस्य प्रसादेन शास्त्रस्य प्रवृत्तिः जाता, आरम्भः जाता। आचार्यवराहमिहिरेण पञ्चसिद्धान्तिकायां सौरसिद्धान्तस्य विविधाः पक्षाः प्रकाशिताः। तत्र सूर्यग्रहणस्य चर्चा नवमे अध्याये सप्तविंशतिपद्येषु कृता अस्ति। वस्तुतः सूर्यग्रहणस्य सन्ति एते पक्षाः महत्त्वपूर्णाः। अर्थात् सूर्यग्रहणे ग्रहणसम्भवासम्भवविचारः, ग्रहणोपकरणानि, परिलेखनिर्माणश्च एतानि विषयानि स्पष्टानि भविष्यन्ति। अत्र ग्रहणसम्भवासम्भवज्ञानमपि विविधविषयाणाम् अधीनम्। तत्र सन्ति एषे विषयाः महत्त्वपूर्णा। तत्र ग्रहणसम्भवासम्भवविचारे भुजांशज्ञानं, स्पष्टतिथिज्ञानं, विपातार्कादीनां साधनम्। तत्र तावत् ग्रहणोपकरणानां विभाजनं निम्नलिखितानुसारेण कर्तुं शक्यते। यथा सूर्यचन्द्रयोः साधनं, पातादिविषयाणां साधनं, स्पष्टतिथिज्ञानं, पर्वान्तज्ञानं, ग्राह्यग्राहकयोः निर्णयः, बिम्बसाधनञ्च, परिलेखनिर्माणञ्च वलनादीनाम् अधीनम् अस्ति। एतेषां सर्वेषां विषयाणां विस्तरेण चर्चा रविग्रहणविषये आचार्यवराहमिहिरेण कृता अस्ति। प्राप्तायां पञ्चसिद्धान्तिकायां नवमे अध्याये निम्नलिखितक्रमानुसारेण सूर्यग्रहणस्य चर्चा वर्तते। तत्र अध्याये अस्मिन् मध्यरविचन्द्रसाधनं, राहुसाधनं, चालनगतिः, स्फुटगतिश्च, रविचन्द्रयोः बिम्बानयनं, लम्बनज्ञानं, दीर्घक्षेपानयनं, लम्बितपर्वान्तानयनं, नतिसाधनं, स्थितिसाधनं चेति एते नवविषयाः अध्याये अस्मिन् वर्णिताः। तत्र ग्रहणाध्याये मध्ये मध्ये अन्ये अपि महत्त्वपूर्णानां विषयाणां, चन्द्रोच्च, शङ्कु, देशान्तरादीनामपि चर्चा कृता वर्तते अध्याये अस्मिन्। प्रचलिते सूर्यसिद्धान्ते अपि पञ्चमो अधिकारः सूर्यग्रहणाधिकारः वर्तते।
तत्रापि सप्तदश श्लोकाः सन्ति। तत्र लम्बन नति दृक्षेप दृक्गति स्थितिविमर्दादीनां चर्चा विस्तरेण वर्तते। तत्र सूर्यग्रहणे छाद्यछादकयोर्वर्णं कीदृशं भवति, तत्र परिलेखनिर्माणविधिः कीदृशः इत्येतेषां विषयाणां चर्चा परिलेखाधिकारे कृता वर्तते। अथ च सूर्यसिद्धान्तस्य ग्रहणपद्धतिः अद्यापि दृक्तुल्यता अस्ति। अतः अध्यायेऽस्मिन् सौरपक्षस्य सूर्यग्रहणविषयिणी अवधारणा प्रतिपादिता वर्तते। तत्र तावद् पाठमध्ये यानि पारिभाषिकपदानि सन्ति तत्र श्लोकेषु एव पठामः। तत्र तावत् मध्यमरविचन्द्रयोः आनयनं पूर्वं कुर्मः। सूर्यग्रहणप्रसङ्गे सर्वादौ मध्यमरविचन्द्रयोः साधनं विहितम् अस्ति। तद्यथा रविसाधनाय वर्तते अयं नियमः। तत्र उक्तम् आचार्यैः द्युगणे अर्को अष्टशतघ्ने विपक्षवेदार्णवे अर्के सिद्धान्ते स्वरखाद्वि द्विनवयोर्यमो उद्धृते क्रमादि अनलदे दले अवन्त्याम्। अर्थात द्युगणे अहर्गणे अर्को अष्टशतघ्ने अर्कः सूर्यः अष्टशतगुणिते विपक्षवेदार्णवे अर्के अर्थात द्विचत्वारिंशदधिकचतुश्शततुल्यं विशोध्य स्वरखाद्वि द्विनवयमोद्धृते नाम द्वौ नव द्वौ द्वौ शून्य सप्तसङ्ख्याभिः विभज्य यत् फलं तत् क्रमाद् दिनदले क्रमेण दिनदले मध्याह्नकाले अवन्त्याम् उज्जैन्यां मध्यं सूर्यः भवति। उज्जैनीनगरे तत् सः मध्यं सूर्यः भवति। तत्र हि सूत्रात्मकं रूपं भवति यत् अहर्गणः गुणितम् अष्टशतसङ्ख्या अनेन गुणफलं यत् गुणफलं प्राप्यते तत् द्विचत्वारिंशत् अधिक चतुर्शत सङ्ख्याभिः विशोधनेन शेषफलं तत् शेषफलं द्वौ नव द्वौ द्वौ शून्य सप्त इति सङ्ख्याभिः विभाजनेन मध्यं सूर्यः। चन्द्रविषये च प्रोक्तमस्ति आचार्येण यत् नवशतसहस्रगुणिते स्वरैकपक्षा पक्षाम्बरस्वरते तूने षट्शून्येन्द्रिय नववसु विषयजिनैः भाजिते चन्द्रः। अर्थात् अहर्गणः नवशतसहस्रगुणिते नवशतसहस्र प्रमितेन अङ्केन गुणिते सति स्वरैकपक्षाम्बरस्वर्तने। अर्थात् षड् सप्त शून्य द्वौ एकं सप्त तुल्यविशोधने सति षट् शून्येन्द्रिय नववशु विषय जिनभाजिते चन्द्रः। अर्थात् द्वौ चत्वार पञ्च अष्ट नव पञ्च शून्य षट् सङ्ख्याभिः भाजिते हि चन्द्रः मध्यं चन्द्रः भवति। अत्र हि सूत्रं निष्पद्यते अहर्गणः गुणितं नवशतसहस्रम्। अनेन यत् गुणफलं प्राप्यते तत् गुणफलं षड् सप्त शून्य द्वौ एकं सप्त अनेन विशोधनेन शेषफलं प्राप्यते। तत् शेषफलं द्वौ चत्वार पञ्च अष्ट नव पञ्च शून्य षड् इति सङ्ख्याभिः विभाजनेन मध्यं चन्द्रः भवति। अस्मिन्नेव क्रमे चन्द्रोच्चादीनामपि विषयाणां साधनं कृतम् आचार्यैः। तत्र तावत् राहुसाधनं राहु नाम क्रान्तिचन्द्रकक्षावृत्तयोः उत्तरसम्पातः नाम क्रान्तिविमण्डलवृत्तयोः उत्तरसम्पातः तन्नाम राहु। ग्रहणे अपि अस्यापि महत्त्वपूर्णं स्थानं भवति। तत्र हि प्रोक्तम् आचार्येण पञ्चसिद्धान्तिकायां विषयेऽस्मिन् त्रिघ्नदशग्ने नवकैकपक्षरामेन्दु दहननाब्दा सहिते च यमवसुभूतार्ण गुणधृतिभक्ता क्रमादराहो चक्रात् तत्पतितं वक्त्रं षड्राशियुतं तु पुच्छाख्यं सहितविवरस्य लिप्ता विक्षेपः सप्तदिशतिः इति। अर्थात् अहर्गणः त्रिघनदशघ्ने अर्थात् सप्तति अधिक द्विशतभिः सङ्गुण्य नवैकपक्ष रामेन्दु दुहनाब्दा नाम
षड् त्रय एकं त्रय द्वौ एकं नव संख्याभिः सहिते योजिते यमवसुभूतार्ण गुणधृतिभक्ता अर्थात एकम अष्ट त्रय चत्वार पंच अष्ट द्वौ संख्याभिः भाजिते सति क्रमाद राहु क्रमेण राहु भवति। चक्रात पतितं राहुमानं द्वादशराशितः विशोधनेन वक्त्रं राहुमुखं षडराशितुं तु षडराशिप्रमितं योजनेन तु पुच्छाख्यं राहुपुच्छं भवति। सहितविवरस्य योगान्तरेण लिप्ताक्षेपः शरादिकं कलाः सप्ततिर्द्विशति नाम सप्ततिधिकं द्विशतप्रमिताः भवन्ति। अत्र आशयोऽयं विद्यते यत् अहर्गणः सप्ततिधिकद्विशतभिः सङ्गुण्य षड् त्रय एकं त्रय द्वौ एकं नव संख्याभिः योजिते सति एकम् अष्ट त्रय चत्वार पञ्च अष्ट द्वौ संख्याभिः भाजिते सति राहुमानं समायाति। राहुमानं विपरीतं चलति अतः तन्मानं द्वादशराशिभ्यः विशोध्य राहुमुखं षड्भिः संयोज्य राहुपुच्छं भवति। राहुमुखपुच्छयोः परं विक्षेपः सप्त्योत्तराधिकद्विशतप्रमितकलातुल्यो भवति। अत्र हि सूत्रात्मकं रूपम् इत्थं भवति यत् अहर्गण गुणितं सप्त्योत्तरद्विशतसङ्ख्या अनेन गुणफलनं यत् गुणफलं तत् षड् त्रय एकं त्रय द्वौ एकं नव संख्यायोजनेन योगफलं प्राप्यते। तत् योगफलम् एकम् अष्ट त्रय चत्वार पञ्च अष्ट द्वौ संख्याभिः विभाजनेन भग्नादिको राहु भवति। द्वादशस्य ऋणं राहु अनेन राहुमुखं ज्ञायते ततः राहु धनं षड्राशि अनेन राहुपुच्छं भवति। इत्थं प्रकारेण राहोः ज्ञानम् आचार्यैः विहितम्। तत्र अनन्तरं रविचन्द्रयोः गतिस्फुटीकरणं बिम्बसाधनञ्च कुर्मः। ग्रहणप्रसङ्गे रविचन्द्रयोः स्पष्टगतिज्ञानमपि आवश्यकं भवति यतोहि गतिवशादेव तयोः मध्यमस्पष्टबिम्बयोः ज्ञानं भवति। तदर्थम् आदौ सूर्यचन्द्रयोः मध्यमगतिक्रमेण निरूपिता अस्ति यत् सूर्यस्य मध्यमा गतिः एकोनपञ्चाशत् कला अष्टविकलात्मा चन्द्रस्य मध्यमागतिः नवत्योत्तर सप्तशतकलाः चतुस्त्रिंशत विकलाः। तत्र श्लोकः प्राप्यते विषयस्य नवति सप्त सतिन्दो चतुस्त्रिंशत विलिप्तिका भुक्ति षष्टिव्यर्के विकलाष्टक च मध्या सहस्रांशो इति। तदनन्तरं सूर्यचन्द्रयोः स्पष्टगतिज्ञानं विहितमस्ति। तत्र हि विषयेऽस्मिन् प्रोक्तमाचार्येण केन्द्रान्तरज्यागुणिता तिथिवर्गो उद्धृता च परिणाम्य तत्कार्मुकं क्षयचयो भुक्तौ मृगकर्कटाद्येषु तत्कालभुक्तिरेषा गेयाहोरा पुरात्रिकी शशिविशेषात् व्यासार्धहता भुक्ति स्फुटभुक्ति हृतास्फुटकरणः इति। अर्थात केन्द्रान्तरज्या गुणिता केन्द्रगति केन्द्रज्यान्तरेण गुणिता तिथिवर्गेणोद्धृता तिथिवर्गेण नाम पञ्चविंशतिः संख्याभिः वर्गेण अस्य वर्गः नाम पञ्चविंशत्युत्तराधिकद्विशतभिः संख्या विभज्य परिणाम्य मन्दपरिधौ फलं परिणामितं भवति। तदा तत्कार्मुकं तस्य फलस्य यत् चापं क्षयचयौ क्रमेण हीनः योज्यश्च भुक्तौ गत्यां भुक्तिनाम गतिः मृगकर्कटाद्येषु मकरादौ कर्कादौ च क्रमेण तत्कालभुक्ति तत् कालगतिः समायाति। अहोरात्रिकी दैनिकी शशिविशेषात् चन्द्रविवरात् गतिः भवति व्यासार्धहता त्रिज्यया गुणिता मध्यगति स्फुटभुक्तिरिता स्फुटगतिः विभक्ताः स्फुटकर्णः स्पष्टकर्णः सूर्यचन्द्रयो भवति सूर्यचन्द्रयोः तत् भवति। अत्र आशयोऽयं विद्यते यत् केन्द्रदैनिकगतिं केन्द्राञ्जन्त्रेण सङ्गुण्य पञ्चविंशत्युत्तरद्विशतभिः संख्याभिः विभज्य मन्दपरिधिवित्ते च परिणामनं विद्धाय यत् चापं लभ्यते तत् चापं मकरादिकेन्द्रे दैनिकमध्यगतौ विशोधनेन कर्क्यादिकेन्द्रे च योजनेन तत्कालिकी ग्रहगति प्राप्यते। दिनद्वयोः
अन्तरम् एव चन्द्रस्य गतिः भवति। मध्यमगतिः विंशतोत्तर एकशतं भीः सङ्गुण्य स्पष्टगत्या विभज्य स्पष्टकरणः समायाति। स्पष्ट ज्ञान करणज्ञानादेव ग्रहकक्षाज्ञानं भवति, ततो सूर्यचन्द्रयोः स्फुटबिम्बानयनं भवति। तत्र सूत्रात्मकं स्वरूपम् इत्थं प्रकारेण विद्यते यत् यदि विंशतोत्तर द्विशतसङ्ख्याभिः ग्रहकेन्द्रगतिः लभ्यते तदा केन्द्रज्यान्तरेण किं फलम्। अनेन यत् फलं प्राप्यते तत् फलं मन्दवृद्ध्यंशेन गुणेन षष्ट्यधिकं त्रिशतसङ्ख्याभिः विभाजनेन परिणामितं फलं प्राप्यते। तत्परिणामितफलं मध्यमग्रहगति धनऋणं फलचापं तात्कालिकी गति। अद्यतन स्वस्तनग्रहयोर्यदन्तरं तन्नाम चन्द्रगतिः। अतः स्पष्टचन्द्रगतौ यदि चन्द्रमध्यमगतिः लभ्यते तदा विंशतोत्तर अधिक एकशतसङ्ख्याभिः किं, तदा ग्रहस्पष्टकरणः। ग्रहयोः कक्षास्पष्टीकरणाय च सूत्रमिदं प्राप्यते यत् यदि चत्वारिंशत्सङ्ख्याभिः पञ्च त्रय चत्वारः सप्तसङ्ख्या प्राप्यते तदा सूर्यस्पष्टकरणेन किमिति, तदा सूर्यकक्षामानम्। तदनन्तरं दशसङ्ख्याभिः चन्द्रस्पष्टकरणेन गुणिनेन चन्द्रकक्षामानम् आयाति। तत्र विषयस्मिन् उक्तम् आचार्येण मुनिकृतगुणेन्द्रियघ्न स्फुटकर्णः खकृतभाजितो अर्कस्य कक्षेति चन्द्रकर्णोदिदिघ्नः कक्षाससाङ्कस्य। बिम्बानेन च उक्तमस्ति आचार्येण खखवसु खमुनीन्द्रविषयाभानो खकृतरतु वसुगुणशशिनः तात्कालिकमानार्थ स्फुटकक्षाभ्यां पृथक् विभजेत। तत्र तावत् श्लोक एतेषां श्लोकानां व्याख्या पश्यामः। षष्व वसु सुखमनिन्द्रियविषयाः, अत्र पञ्च एक शून्य अष्ट शून्यं शून्यम् इति संख्या, ततः भानोः सूर्यस्य खकृतवसु रतुवसु गुणः, अर्थात् त्रयः अष्ट षड् चतुर्थ शून्य शशिनः चन्द्रस्य तात्कालिकमानार्थं तात्कालिकबिम्बमान ज्ञानार्थं स्फुटकक्षाभ्यां रविचन्द्रयोः स्पष्टकक्षाभ्यां पृथक् विभजेत, पृथक्तया भाजनेन भवति। अत्र आशयोऽयं विद्यते यत् पञ्च एकं शून्य अष्ट शून्यं शून्यम् इति सङ्ख्या स्पष्टसूर्यकक्षामानेन त्रय अष्ट षड् चतुर्थ शून्य इति सङ्ख्या च स्पष्टचन्द्रकक्षामानेन तयोः स्पष्टसूर्यचन्द्रयोः तात्कालिकं बिम्बमानं भवति। अर्थात् सूत्ररूपं प्राप्यते यत् पञ्च एकं शून्य अष्ट शून्यं शून्यम् इति स्पष्टसूर्यकक्षया विभाजनेन सूर्यस्य तात्कालिकं बिम्बमानं समायाति। ततः अष्ट त्रय अष्ट षड् चतुर्थ शून्य इत्यनेन स्पष्टचन्द्रकक्षा विभाजनेन विभाज्य चन्द्रस्य तात्कालिकबिम्बमानं भवति। तत्र तावत् सूर्यसिद्धान्तानुसारेण लम्बनं दृक्क्षेपयोरानयनं पश्यामः। पञ्चसिद्धान्तिकायां लम्बनानयनविषये प्रतिपादितम् आचार्यैः दित्यन्तविलग्नज्या काष्ठान्तज्या हता स्वलम्बहृता मध्याजाग्निव्यासार्धभाजिता वर्गिता सा च इति। अत्र आशयोऽयं यत् तिथ्यन्तकालिकस्थलग्नस्य ज्या परं क्रान्तिज्या गुणिता लम्बज्यया विवक्ता, तत्फलं मध्यजया सङ्गुण्यव्यासार्धेन च विभज्य यत् फलं तस्य वर्गः यत् समायाति तेन माध्यमेन लम्बनं भवति। तत्र तिथ्यन्तलम्बनज्या गुणितं परं क्रान्तिज्या विभाजनं लम्बज्या अनेन भाजिते सति फलम्, फलवर्गः लम्बनांशः। किञ्च लम्बनस्वरूपं पश्यामः। तत्र क्षेत्रे अस्मिन् भू भूकेन्द्रं प्रि पृष्ठस्थानं ख खमध्यं र गर्भीयसूर्यः च गर्भीयचन्द्रः र रविकक्षायां लम्बितः पृष्ठीयचन्द्रः च चिह्नं चन्द्रकक्षायां
लम्बितः पृष्ठीयसूर्यः, र र रविकक्षायां लम्बनं, च च चिह्नं चन्द्रकक्षायां लम्बनं। प्रचलिते सूर्यसिद्धान्ते लम्बनविषये आचार्येण प्रतिपादितं वर्तते, एकज्या वर्गतश्छेदो लब्धं दृकगतिजीवया, मध्यलग्नार्कविश्लेषज्या छेदेन विभाजिता, रविन्दो लम्बनं गेया प्राक्पश्चात् घटिकादिकं, मध्यलग्नाधिके भानौ तिथ्यन्तात् प्रविशोधयेत, धनम् ऊने असकृत्कर्म यावतः सर्वं स्थिरी भवेत् इति। दृक्षेपानयनं तु प्रोक्तम् आचार्यवराहमिहिरेण इत्थं मध्यज्या कृतिविश्लेषितां पृथक् स्थाप्य मूलमेकस्य, सवितरतु दिक्षेपाख्यं संवृत्त्यर्थं पृथक् स्थाप्यम् इति। अत्र आशयोऽयं विद्यते यत् मध्यज्यावर्गात् फलं विशोध्य द्विधा संस्थाप्य, एकत्र मूलग्रहणेन दिक्षेपः समायाति। अर्थात् मध्यज्यावर्गम् ऋणफलवर्गम् अस्य मूलग्रहणेन फलम्, अनेन यत् मूलं प्राप्यते तन्नाम दृक्षेपः। सूर्यसिद्धान्ते अपि प्रचलिते एषा एव रीतिः प्रतिपादिता, आचार्येण तत्रोक्तं मध्योज्यया अभ्यस्ता त्रिज्याप्तावर्गितं फलं, मध्यज्या वर्गविश्लिष्टं दृक्षेपशेषतः पदं, तत्त्रिज्या वर्गविश्लेषानमूलं शङ्कु सदृग्गति, नतांशबाहुकोटिज्ये स्फुटे दृक्षेप दृग्गति इति। एतदनन्तरं लम्बितपर्वान्तस्य ज्ञानं दृक्षेपलम्बनवशात् विधीयते। तत्रोक्तम् आचार्येण शङ्कु अङ्गुलाख्यविंशतिसत्कृत्योरन्तरेण विश्लेषात् स्थितिवर्गानमूलं द्विनवकाहत तद्विभज्य कक्षायां भागविशेषास्थिति वतितिथ्यान्ता नामतः पुनः पुनस्तत् स्यात्, एवं मृग्यकालस्तु उत्पन्नो यावद्विशेषः इति। अर्थात् शङ्क अङ्गुलाख्य शङ्कु अङ्गुलं विंशतिशतकृत्योरन्तरेण, विंशत्युत्तर एकशतवर्गान्तरेण विश्लेषात् स्थितिवर्गानमूलं वर्गमूलं ग्राह्यं, तदनु द्विनवकाहतं नवसङ्ख्यायाः द्विका द्विगुण्येन अर्थात् अष्टादश भिः सङ्गुण्य तद्विभज्य गुणनफले सूर्यचन्द्रकक्षाभ्यां विभज्य कक्षायां भागविशेषः प्राप्ता फलचापांसः तिथिविय तिथ्यन्ततन्नामतः, तिथिं प्रकल्प्य मुक्तभोग्यज्ञानप्रकारेण पुनः पुनः तत् स्था मुहुर्मुहुः एव करणीयम्। एवं मृग्य इयं प्रक्रिया सुदितया विधेया कालस्तुत्पन्नो यः काल उत्पद्यते यावद्विशेषः, यच्छेपः लभ्यते तत् लम्बित पर्वांत कालमानं भवति। तत्र अनन्तरं तावत् सूर्यसिद्धान्तानुसारेण नत्यानयनं पश्यामः। सूर्यग्रहणे महत्त्वपूर्णोऽयं विषयः नति साधनं, मध्यमस्पष्टसरयोरन्तरं नाम नतिः। तत्र नवमे अध्याये पञ्चसिद्धान्तिकायां चतुर्विंशतितमे पञ्चविंशतितमे श्लोके नतिस्फुटीकरणं प्रतिपादितं वर्तते। इत्थं यथा हि उक्तमाचार्येण अविशेषाददृक्षेपं वश्वेक्नं विभज्य कक्षायां लब्धान्तरचापांसा मध्यज्या दिग्वशेन नति, ज्याविधिना विक्षेपं तत्कालं प्राप्य तेन सहितो न स्पष्टानति प्रमाणैः स्वयि स्वयि ग्रासं स्थितं च वदेत्। अर्थात् अविशेषाददृक्षेपं प्राप्तदृक्षेपफलं वश्वेकगणं अष्टादशभिः सङ्गुण्य विभज्य भागं दत्त्वा कक्षाभ्यां रविचन्द्रयोः कक्षामानाभ्यां लब्धान्तरचापांशाः प्राप्तफलयोः चापान्तरांशाः मध्यज्यादिगवशेन, अर्थात् यस्यां दिशि मध्यज्या भवति तद्दिक्का नतिर्भवति नतिः भवति। एतदनन्तरं ज्याविधिना ज्यागणितेन विक्षेपेन चन्द्रविक्षेपमानं तत्कालं तत्कालिकम् अभीष्टकालिकं सम्प्राप्य तेन मानेन सहितोना योगम् अन्तरं च करणीयं, विक्षेपवशात् स्पष्टानति स्पष्टनति भवति। प्रमाणैः एतन्नत्या स्वयि स्वयि ग्रासं ग्रहणे अभीष्टकालिकग्रासः स्थितं स्थितिकालं च वदेत साधयेत। अत्र आशयोऽयं विद्यते यत् दृक्षेपम् अष्टादशभिः सङ्गुण्य सूर्यचन्द्रकक्षाभ्यां क्रमेण विभज्य तत्लब्धिचापान्तरांशेन नतिः समायाति।
किञ्च मध्यज्या दिग्वशात् नतिरधिज्ञानमपि विधीयते। चन्द्रस्य स्पष्टसरज्ञानानन्तरं मध्यमनतिविक्षेप्यो संस्कारेण स्पष्टा नतिः समायाति। अनया नत्या एव सर्वेषां स्थितिः ग्रासादिविषयाणां ज्ञानं सरलतरया भवति। तत्र सूत्रात्मकं स्वरूपं नत्या भवति प्राप्यते यत् नतिज्या बराबरः नतज्या इत्युक्ते परं लम्बनज्या गुणितं दृक्षेपः त्रिज्या भक्तः। अनन्तरम् अष्टादश गुणितं त्रिज्या गुणितं दृक्षेपः विभागे सति त्रिज्या गुणितं ग्रहवर्गः अनेन नतज्या प्राप्यते। नतिज्यायाः क्षेपः तत्र त्रिज्या त्रिज्याः विभाजनं भविष्यति अतः प्राप्यते अवशेषः अष्टादश गुणितं दृक्षेपः भाग्नं ग्रहकरणः। तत्र चित्रमाध्यमेन अपि द्रष्टुं शक्यते अत्र क्षेत्रे अस्मिन् क कदम्ब स्थानं वि वित्रिभं क्ष ख स्वस्तिकं वि पर क्रांतिवृत्तं वि ख क दृक्षेपवृत्तं प्रि चंद्रकक्षायां पृष्ठीयः रवि र गर्भीय रवि र प्रि दृग्लम्बनं र वि वित्रिव अर्कांतरं ख ल दृग्नतिः वि ख दृक्षेपचापं क ल न र ग्रहोपरिगत कदम्ब प्रोतवृत्तं क प्रि प पृष्ठोपरिगत कदम्ब प्रोतवृत्तं। अत्र क्षेत्रे अस्मिन् र प स्पष्टलम्बनं ख प र दृग्वृत्तं ख र रविर्नतांशचापं क ख दृग्गति। इत्थं दृक्षेपसाद सूर्यसिद्धान्ते नतिसाधनं कृतम् आचार्यैः। यथोक्तं सूर्यसिद्धान्ते तत्र तावत् सूर्यसिद्धान्ते नतिसाधनविषये उक्तम् आचार्येण दृक्षेप शीततिग्मांशो मध्यभक्ताराहतः तिथिघ्नत्रिज्यया भक्तो लब्धं सावनतिर्भवेत् दृक्षेपात् सप्तहितात् भवेद् अवनतिफलम् अथवा त्रिज्यया भक्तात् सप्तसप्त सङ्गुणात् मध्यज्यादिगवशात् सा च विज्ञेया दक्षिणोत्तरा सेन्दुविक्षेपदिक्षाम्ये युक्ता विश्लेषिता अन्यथा इति। नतिप्रयोजनविषये अपि आचार्येण प्रोक्तं सूर्यसिद्धान्ते तया स्थितिविमर्दार्ध ग्रासाद्यं तु यथोदितं प्रमाणं बलनाभीष्ट ग्रासादि हिमरश्मिवत् इति। अनन्तरं सूर्यग्रहणे स्थितिसाधनं यत् प्रतिपादनं तन् पश्यामः। ग्रहणे स्पर्शकालाद् आरभ्य मोक्षकालपर्यन्तं स्थितिकालः भवति। तत्र मध्यग्रहणं तिथ्यन्ते भवति इति सिद्धान्तात् स्पर्शकालस्थित्यर्थः कालयोः लम्बनघटिकादिकं विज्ञाय तयोरन्तरं स्थित्यर्थेन युते सति स्पष्टः स्थित्यर्थः भवति। यदि लम्बनस्य दिशा भिन्ना भवति तदानीं तयोः स्पर्शकालस्थित्यर्थलम्बनघटिकयोः योगेन स्पर्शकालस्य स्थितिः समायाति। अनेनैव प्रकारेण मोक्षकालस्य अपि ज्ञानं भवति। विषयेऽस्मिन् पञ्चसिद्धान्तिकायाम् आचार्येण प्रोक्तम् अवनतिवर्गजहयात् रविन्दुपरिणामयोगदलवर्गात् तन्मूलात्तु द्विगुणात् तिथिभुक्तवदादिशेतकालं तिथ्यवनामो ग्रहणादिना च विश्लेषितु स्थित्यां गोलान्नत्वे देयस्त्वनामो मोक्षिकस्यैवं। प्रचलिते सूर्यसिद्धान्ते अपि एषा एव रीति स्थितिग्रासादीनां साधने प्रयुक्ता अस्ति। यथा हि सूर्यसिद्धान्ते भणितम् आचार्यैः स्थित्यर्थो न नाधिकात् प्राग्वत् तिथ्यन्तात् लम्बनं पुनः ग्रासमोक्षोद्भवं साध्यं तन्मध्ये हरिजान्तरं प्राक्कपाले अधिकं मध्याद् भवेत् प्राग्रहणं यदि मोक्षिकं लम्बनं हीन पश्चार्धे तु विप्रयः तदा मोक्षस्थितिदले देयं प्राग्रहणे तथा हरिजातं जातरकं सोद्यं यत्रैतत् स्याद्विप्रयः। एतदुक्तं कपालैक्ये तद्भेदे लम्बनैकता स्वे स्वे स्थितिदले योज्या विमर्दार्धे अपि चोक्तवत्। अयभो छात्राः इदं सूर्यग्रहणस्य स्वरूपं वन्तः चित्रमाध्यमेन द्रष्टुं शक्यते। अत्र क्षेत्रे अस्मिन् सूर्यबिम्बं च चन्द्रबिम्बं भू भूबिम्बं सु च रविकर्णः च भू चन्द्रकर्णः। इदानीं सारांशरूपेण वयं वक्तुं शक्नुमः
यत् सौरसिद्धान्तानुसारेण रविग्रहणस्य समीक्षणेन समयान्ति निम्नलिखिताः विषयाः। निष्कर्षरूपेण प्रचलिते सूर्यसिद्धान्ते वराहमिहिरोक्त पञ्चसिद्धान्तिकायाञ्च ग्रहणविषये न हि कश्चन सैद्धान्तिको भेदः दृश्यते। पञ्चसिद्धान्तिकायां सौरपक्षीयाः सर्वे अपि ग्रहणविषयाः वर्णिताः सन्ति, परन्तु परिलेखस्य चर्चा विस्तरेण न प्राप्यते। स्फुटबिम्बान्यस्य वसिष्ठारिति वराहमिहिरेण प्रतिपादिता वर्तते। लम्बितपर्वान्तस्य ज्ञानं बिम्बज्ञानं स्पष्टनतिज्ञानञ्च सूक्ष्मतया विहितं वर्तते। साम्प्रतिकोपलब्धे सूर्यसिद्धान्ते पञ्चसिद्धान्तिकायाः एव आश्रयः गृहीतः वर्तते। इत्थं प्रकारेण सूर्यसिद्धान्तानुसारेण सूर्यग्रहणस्य सर्वे अपि पक्षाः अत्र आलोचिताः व्याख्यायिताः। इत्युक्त्वा विरमामि। जयतु संस्कृतं, जयतु भारतं। धन्यवादः।